उक्तवन्तौ वरस्मत्तो म्रियतामतिकेशवम्। श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम विद्यावुभावपि किमन्येन वरेत्राण एतावद्धिवृतं मम। ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत्। विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिनयत्रोर्वी सलिलेन परिप्लुता। ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः। एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या दिव्यास्तु भूयः शृणु वदामि ते। इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।